वेलकम टू EPG पाठशाला। स्वागतं भवद्भ्यः। अधुना 12 पाठः। अस्मिन् पाठे मुख्याः अंशाः भवन्ति अकस्सवर्णे दीर्घः, ऋतिसवर्णे ऋर्वा, ऋतिसवर्णे ळृळवा इति वार्तिकद्वयं, सर्वत्र विभाषा गोः इति सूत्रम्, अवङ्स्फोटायनस्य इन्द्रे च प्लुतप्रगृह्य अचिनित्यम्, इकोसवर्णे शाकल्यस्य ह्रस्वश्च, ऋत्यकः, प्रत्यभिवादे शूद्रे इत्येतानि सूत्राणि अस्मिन् पाठे विचार्यन्ते। तत्र अकस्सवर्णे दीर्घः इति सूत्रम्, इको एणजि इति सूत्रात् अचीत्यनुवर्तते, एकः पूर्वपरयोः इत्यधिकृतं। ततः च अकः सवर्णे अचिपरे पूर्वपरयोः स्थाने एको दीर्घः आदेशः स्यात् इति सूत्रार्थः लभ्यते। उदाहरणानि यथा दैत्य अरिः, दैत्यारिः, श्री ईशः, श्रीशः, विष्णु उदयः, विष्णु उदयः इत्येवम्। अत्र प्रश्नः, सूत्रार्थे अचि इति किमर्थं निवेश्यते? अकः सवर्णे अचिपरे इत्येवम् अचि इति किमर्थं निवेश्यते इति। नाज्झलौ इति सूत्रेण अचां हलाञ्च परस्परसावर्ण्यं प्रतिषिध्यते। तस्मात् अकस्सवर्णः, अकः सवर्णः हल् नास्ति एव। तथा च अकस्सवर्णे परे इत्यलं किमर्थम् अकः सवर्णे अचिपरे इत्युच्यते इति प्रश्नः। तत्र समाधानं, कस्य कस्य वर्णस्य कः कः वर्णः सवर्णः इति ज्ञानात् परमेव अणुदित्सवर्णस्य चाप्रत्ययः इति सूत्रप्रवृत्तिः। तथा च अकारादिवर्णैः तत्तत्सवर्णानां ग्रहणं सम्भवति। ग्रहणकशास्त्रप्रवृत्तेः पूर्वम् अयुण् ऋक् इत्यादि सूत्रस्थाः ये वर्णाः ते तु स्वसवर्णान् न गृहीष्यन्ति। कस्य कस्य वर्णस्य कः कः वर्णः सवर्णः इति व्यवस्था च तुल्यस्य प्रयत्नं सवर्णं नाज्झलौ इति वचनद्वयेन उच्यते। तत्र नाज्झलौ इति सूत्रे अच्युपदेन दीर्घस्य इवर्णस्य अग्रहणात् इकारशकारयोः स्थानप्रयत्नतुल्यत्वेन प्राप्तस्य सावर्ण्यस्य प्रतिषेधः न सिद्ध्यति। तथा च कुमारी शेते इत्यादौ अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः प्राप्नोति। तद्वारणार्थम् इको एणजि इत्यतः अचीत्यनुवर्त्य अकः सवर्णे अचिपरे इति सूत्रार्थो वक्तव्यः। इदानीम् अस्मिन् सूत्रे ऋतिसवर्णे ऋर्वा, ऋतिसवर्णे ळृळवा इति वार्तिकद्वयं पठ्यते। अकः सवर्णे दीर्घः इत्यत्र कौमुद्याम् इदं पठितं। तत्र वस्तुतः ऋति ऋर्वा, ळृति ळृळवा इत्येव वार्तिकस्वरूपं। कौमुद्यां तु ऋतिसवर्णे ऋर्वा वाच्यं, ळृतिसवर्णे ळृळवा वाच्यम् इत्येवं तत्र वार्तिकाकारः उक्तः। ऋति ऋर्वा, ळृति ळृळवा इत्येव वार्तिकस्वरूपं वस्तुतः। तत् सूत्रस्थं सवर्णपदं वार्तिके योजितं कौमुदीकृत। अकः ह्रस्वे सवर्णे ऋकारे परे पूर्वपरयोः स्थाने ऋ इति अज्भक्तिविशिष्टरेफद्वयरूपः द्विमात्रिकः ईषत्स्पृष्टप्रयत्नवान् वर्णविशेषः अच् एकादेशो वा स्यात् इति प्रथमवार्तिकार्थः। अकः ह्रस्वे सवर्णे ऋकारे परे पूर्वपरयोः स्थाने ळृ इति अज्भक्तिविशिष्टलकारद्वयरूपः द्विमात्रिकः ईषत्स्पृष्टप्रयत्नवान् वर्णविशेषः अच् एकादेशो वा स्यात् इति द्वितीयवार्तिकार्थः। सूत्रात् सवर्णपदमनुवर्त्य वार्तिकार्थो वक्तव्यः। अन्यथा दधि ऋकारः, दधि ळकारः इत्यादौ असवर्णे ऋति ळृति चापि वार्तिकं प्रवर्तेत। होतृ ऋकारः, होतृ ळकारः, गमृ ऋकारः, गमृ ळकारः इत्यादि स्थले अस्य वार्तिकद्वयस्य प्रवृत्तौ होतृऋकारः, होतृऋकारः, गमृऋकारः, गमृळकारः इत्येवं रूपाणि विकल्पेन सिद्ध्यन्ति। ऋति ळृति इत्येवं तपरकरणात् दीर्घे ऋवर्णे वार्तिकमिदं
न प्रवर्तते इति स्थितिः। यथा अयोगवाहानाम् अट्प्रत्याहारे उपदेशः स्वीक्रियते तथा अस्मिन् वार्तिकद्वये विहितयोः वर्णविशेषयोः अच् प्रत्याहारे उपदेशः इति स्वीक्रियते। तथा च तयोः अच्त्वात् प्लुतः सिद्ध्यति। अच् प्रत्याहारेपि अयुण् सूत्रानन्तरमेव अनयोः वर्णयोः वर्णविशेषयोः उपदेशः। अन्यथा तयोः अण्त्वे सति उरण्रपरः इति रपरत्वं प्रसज्येत। इदं वार्तिकं प्रत्याख्यायते। तथा हि यदा ऋकारयोः संहिता भवति तदा रेफद्वयवान् विवृतप्रयत्नवान् स्थानी। तयोः स्थाने भवन् एकादेशः रेफद्वयवत्वसाम्येन ऋ भवितुमर्हति। विवृतप्रयत्नवत्वसाम्येन दीर्घः ऋवर्णोऽपि भवितुमर्हति। तथा ऋकार ऋकारयोः सन्धौ रेफवान् लकारवान् विवृतत्ववान् स्थानी। तयोः स्थाने भवन् एकादेशः रेफवत्वसाम्येन ऋ लकारवत्वसाम्येन ळ विवृतवत्वसाम्येन दीर्घः ऋवर्णो वा भविष्यत्येव। तथा च स्थानेन्तरतमसूत्रेणैव इष्टसिद्धिम् आश्रित्य इदं वार्तिकद्वयं तुल्यास्य सूत्रे भाष्ये प्रत्याख्यातम्। ऋवर्णे ळवर्णे च अजिभक्तिरस्तीत्यत्र किं प्रमाणम् इति चेत् वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति पक्षः स्वीकृतः भाष्ये मातॄणाम् इत्यादौ नत्वादिसिद्ध्यर्थम्। यदि वर्णैकदेशानां वर्णग्रहणेन ग्रहणं न स्यात् तर्हि प्रलूय खट्वाभिः वाचा तरति इत्यादौ दोषः प्राप्नोति। परन्तु दीर्घादिति तुग्विधानसामर्थ्यात् प्रलूय इत्यादौ अतोभिस ऐस् इत्यत्र तपरग्रहणसामर्थ्यात् खट्वाभिः इत्यादौ नौद्व्यचः इति सूत्रे नौग्रहणसामर्थ्यात् वाचा तरति इत्यादौ च दोषो न भविष्यति इति ज्ञापकैः समाहितं भाष्ये। भेदेन अप्रतिभासमानेषु वर्णावयवेषु अवयवसदृशस्वतन्त्रवर्णाश्रयाणि कार्याणि न भवन्ति इति ज्ञापकैः साधितम्। यदि वर्णैकदेशानां वर्णग्रहणेन ग्रहणं स्यात् तर्हि प्रातर् ऋतम् इत्यत्र रोरि इति रेफलोपापत्तिः तद् ऋकारः इत्यादौ तोर्लि इत्यनेन परसवर्णापत्तिश्च स्यात्। परन्तु तथा दोषाशङ्का वा समाधानं वा भाष्यकृता यतः न कृतम् अतः ज्ञायते ऋकारे ळकारे च रेफं परितः अजिभक्तिः अस्ति इति। तथा च तया व्यवधानात् रोरि तोर्लि इति न प्रवर्तते। यत्तद्रेफात् परं भक्तेः इति हयवरट् सूत्रभाष्यवाक्यमपि अजिभक्तिसत्त्वे प्रमाणं भवितुमर्हति। इदानीं सर्वत्र विभाषा गोः इति सूत्रम्। येङः पदान्तादति इत्यतः पदान्ताद् इत्यनुवर्तते। प्रकृत्यान्तः पादम् अव्यपरे इति सूत्रात् प्रकृत्या इत्यनुवर्तते। तथा च गोशब्दावयवः यः पदान्तः येङ् तस्मादकारे परे पूर्वपरवर्णौ विकल्पेन प्रकृत्यास्थः सर्वत्र नाम लोके वेदे च इति सूत्रार्थः भवति। प्रकृतिशब्दोऽत्र स्वभाववाची प्रकृत्या अवतिष्ठते स्वस्य यः भावः तम् अपरित्यज्य वर्तते इत्यर्थः। तथा च पूर्वरूपादिकं न स्यादत्र। यथा गो अग्रम् इति स्थिते विकल्पेन प्रकृतिभावे गो अग्रम् इति, प्रकृतिभावाभावे पूर्वरूपे गोग्रम् इति। प्रकृत्यान्तः पादम् अव्यपरे इति सूत्रस्य नान्तः पादम् अव्यपरे इति पाठान्तरमप्यस्ति। द्वावपि पाठौ भाष्यसम्मतावेव, फलमपि तुल्यं। तथा हि नान्तः पादमिति पाठे ततः सर्वत्र विभाषा गोः इत्यत्र नेत्यनुवर्त्य गोशब्दस्य अकारे परे यद्यत् प्राप्तं तत्सर्वं विकल्पेन न भवति इत्यर्थः उच्यते। अत्र मनोरमायां तु फलभेदः प्रदर्शितः। तथा हि न इत्यनुवर्त्य व्याख्याने अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायेन पूर्वरूपस्यैव विकल्पेन निषेधः सिद्ध्यति। तथा च एचोयवायावः इत्यनेन अवादेशे गवग्रम् इत्यनिष्टमपि आपद्येत। तस्मात् प्रकृत्या इत्येव पाठः युक्तः इति तदाशयः। परन्तु बाध्यसामान्यचिन्तामाश्रित्य यद्यत् प्राप्तं तत्सर्वं न इत्यर्थस्वीकारेण स दोषः न भविष्यति इति नागेशाभिप्रायः। इदानीं
अवङ् स्फोटायनस्य इति सूत्रम् एङः पदान्तादति सर्वत्र विभाषा गोः इत्यतः एङः पदान्तात् गोः इति पदानि अनुवर्तन्ते अनेन सूत्रेण अवङादेशः विकल्पेन विधीयते पूर्वसूत्रात् विभाषापदानुवृत्त्या विकल्पविधित्वमिति दीक्षितादीनां मतं तेषां मते स्फोटायनग्रहणम् आदरप्रदर्शनार्थं नागेशमते तु स्फोटायनग्रहणादेव विकल्पसिद्धिः इति भेदः अति इत्यस्य अनुवृत्तिः पूर्वसूत्रपर्यन्तमेव एङः पदान्ताद् अति इति सूत्राद् अति इति पूर्वसूत्रपर्यन्तमेव अनुवर्तते अत्र तु अचीत्येव अनुवर्तते एवञ्च पदान्तात् गोशब्दावयवात् एङः अचिपरे अवङादेशः स्यात् स्फोटायनस्य मतेन इति सूत्रार्थः अवङः ङित्वात् अन्तादेशस्य भवन् आदेशः ओकारस्य स्थाने भवति अन्तस्य स्थाने भवन् आदेशः ओकारस्य स्थाने भवति तथा च गो अग्रम् इत्यत्र संहितायां गवाग्रं गो अग्रम् इति रूपत्रयम् अत्र भवति सन्निपातपरिभाषायाः अनित्यत्वात् दीर्घः गो अग्रम् इत्यत्र अचिपरे ओकारस्य अवङादेशे कृते गव अग्रम् इति जाते सवर्णदीर्घैकादेशे गवाग्रम् इति सवर्णदीर्घैकादेशं प्रति निमित्तीभूय अवङादेशः स्वनिमित्तभूतं सन्निपातं विहन्ति कष्टायक्रमणे इत्यादि निर्देशेन तस्याः परिभाषायाः अनित्यत्वज्ञापनात् प्रकृते तदप्रवृत्तौ सवर्णदीर्घः सिद्ध्यति गवाग्रम् इति सिद्ध्यति पदान्तादित्यनुवृत्तेः फलं भवति गवि इत्यादौ अवङादेश अभावः ननु गवामक्षीवा इत्यर्थे गो अक्ष इति स्थिते गवाक्ष इत्यवङादेशविशिष्टमेव रूपम् इष्यते परन्तु अस्य सूत्रस्य वैकल्पिकत्वात् गोग्रं गो अग्रं गवाग्रम् इत्यत्र इव रूपत्रयं कथं न इति चेत् अत्र व्यवस्थितविभाषा आश्रीयते तथा हि सूत्रमिदं क्वचिल्लक्ष्ये प्रवर्तते क्वचिल्लक्ष्ये न प्रवर्तते लक्ष्यभेदेन प्रवृत्ति अप्रवृत्तिभ्यां सूत्रस्य वैकल्पिकत्वं तु सम्पन्नं न तु प्रतिलक्ष्यं प्रवृत्ति अप्रवृत्तिभ्याम् अवङ् विकल्प्यते देवत्रातो गणोग्राहः इति योगे च सद्विधिः मिथस्तेन विभाष्यन्ते गवाक्षः संशितव्रतः इति व्यवस्थितविभाषास्थलसङ्ग्रहश्लोकः भाष्ये वर्तते अन्य यद्यपि अस्मिन् श्लोके केचन शब्दाः सङ्गृहीताः तथापि अन्यान्यपि व्यवस्थितविभाषास्थलानि भाष्यसम्मतानि सन्त्येव यथा अग्नीत्प्रेषणे परस्य च अजेर्व्यघञपोः इत्यादि गवाक्ष इत्यत्र इव गवेन्द्र इत्यत्रापि त्रैरूप्य अभावः व्यवस्थितविभाषा आश्रयणेन सिद्ध्यति परन्तु भाष्यकृता व्यवस्थितविभाषात्वं गवाक्ष इत्यादि स्थले नित्यत्वार्थम् आश्रितं भाष्योक्तलक्ष्याण्येव व्यवस्थितविभाषा आश्रयणेन साधनीयानि अथ इन्द्रे च इति सूत्रं क्वचित् भाष्यपुस्तके इन्द्रे च इति चशब्दरहितः पाठः दृश्यते इगोयणचि इत्यतः अचीत्यनुवर्तते इन्द्रावयवे अचिपरे गोशब्दावयवस्य एङः अवङ् स्यात् इति सूत्रार्थः गो इन्द्र ओकारस्य अवङादेशे गव इन्द्र गुणे गवेन्द्रः इति इन्द्रशब्दावयवे अजि इत्यर्थकरणात् गो इन्द्रयज्ञ इत्यादि स्थलेपि तत्र गवेन्द्रयज्ञः इति सिद्ध्यति तथा हि गोशब्दादि इन्द्रशब्दः समासे एव भवितुमर्हति ततश्च यदि गोशब्दादि इन्द्रशब्दे परे इत्यर्थः तर्हि इन्द्रशब्दस्य यत्र उत्तरपदत्वं गवेन्द्रः इति तत्रैव स्यात् गवेन्द्रयज्ञ इत्यादि स्थले न स्यात् इदानीं प्लुतप्रगृह्य अचि नित्यम् इति सूत्रम् अचि इत्यनुवर्तमाने पुनः अचिग्रहणं प्रत्यासत्य यत्र अचि अनयोः प्रकृतिभावः तदज् निमित्तककार्यस्यैव तेन अभावः इत्यर्थलाभार्थं तेन जानु उ अस्य रुजति जानू अस्य इत्यादौ सवर्णदीर्घरूपसन्धिः भवत्येव इति शेखरे तदाशयः इन्द्रे च इति अनन्तरपूर्वसूत्रं प्रति इगोयणचि इति सूत्रात् अचीत्यनुवर्तते तदेव अस्मिन्नपि अनुवर्त्यताम् किमर्थं पुनः अजिग्रहणम् इति प्रश्नः उत्तरं तु
अस्मिन् सूत्रे अजिग्रहणाभावे यद्यपि अनुवृत्त्या अचपदं लभ्यते तथापि यथा उ अस्य इत्यादौ निपात एका जनाङ् इति सूत्रेण उ इत्यस्य प्रगृह्यत्वात् अचिपरे प्रकृतिभावः तथा जानु उ अस्य इत्यादौ पूर्वेण उकारेण संहितायामपि प्रकृतिभावः आपद्येत अचिपरे प्लुतप्रगृह्ययोः प्रकृत्या अवस्थानम् इति तदार्थः पुनरजिग्रहणसामर्थ्यात् तु यस्मिन्नचिपरे प्रकृतिभावः विधीयते तत्संहितानिमित्तकविकृतिः न भविष्यति इत्यर्थसिद्ध्यति तथा च पूर्वेण संहितायां तन्निमित्तकविकृतिः सिद्ध्येदेव इदानीं शेखरे वर्तते नित्यमिति किं वाग्रहणनिवृत्त्यैव तल्लाभः इति प्रश्नः सर्वत्र विभाषा गोः इत्यतः विभाषाग्रहणम् अवङ्स्फोटायनस्य इत्यतः स्फोटायनस्येति वा नानुवर्तते इन्द्रे च इति अवङादेशारम्भ सामर्थ्यात् तथा च नित्यग्रहणं विनापि नित्य एव प्रकृतिभावः भविष्यति खलु इति प्रश्नः उत्तरं तु हरि ईशौ इत्यादि सवर्णपरकत्वे प्रगृह्यत्वप्रयुक्तः प्रकृतिभावः सावकाशः चक्री अत्र इत्यादि प्रगृह्येतरस्थले इकोसवर्णे शाकल्यस्य ह्रस्वश्च इति ह्रस्वसमुचितप्रकृतिभावः सावकाशः हरि एतौ इत्यादि स्थले प्रगृह्यत्वप्रयुक्तस्य इकोसवर्णे इत्यनेन विहितस्य च प्राप्तौ परत्वात् इकोसवर्णे इति ह्रस्वसमुचितप्रकृतिभावः प्राप्नोति नित्यग्रहणसामर्थ्यात् तु सोऽपि बाध्यते अनेन अवधारणार्थकेन नित्यशब्देन प्रकृतिभावादन्यत् सर्वं व्यावर्त्यते इति इदानीम् इकोसवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रम् येङः पदान्तादति इत्यतः पदान्तात् इति प्रथमान्ततया अनुवर्तते प्लुतप्रगृह्याः अचीत्यतः अचीत्यनुवर्तते शाकल्यग्रहणेन विकल्पः फलति पदान्ताः इकः असवर्णे अचिपरे प्रकृत्या स्युः ह्रस्वश्च वा इति सूत्रार्थः अत्र शेखरे एवमस्ति वेति ह्रस्वयणोः विधानसामर्थ्यात् तु न विकल्पसिद्धिः अपदान्तादौ यणश्चरितार्थत्वात् इति तद्विवरणं शाकल्यग्रहणं विनापि विकल्पः सिद्ध्यति खलु इक एव यणादेशो विधीयते अचिपरे इक एव ह्रस्वोपि विधीयते अचिपरे यदि एकेन अन्यस्य बाधः स्यात् तर्हि सः व्यर्थः स्यात् तथा च विधिसामर्थ्यादेव उभयमपि सिद्ध्यति इति प्रश्नाशयः समाधानं तु यणादेशः नद्यः इत्यादौ अपदान्ते चरितार्थः तस्मात् पदान्तस्थले ह्रस्वः यणादेशं बाधेत विकल्पेन विधानात् तु यणादेशोऽपि सिद्ध्यति इति अत्र कौमुदी ह्रस्वविधानसामर्थ्यादेव प्रकृतिभावे सिद्धे तदनुकर्षणार्थश्चकारः व्यर्थः इति भाष्ये स्थितम् इति तद्विवरणम् इकोसवर्णे शाकल्यस्य ह्रस्वः इत्येवमुच्यमाने असवर्णे अचिपरे पदान्तस्य ईकः ह्रस्वः स्यात् इत्यर्थप्रतीत्या प्रकृतिभावः न सिद्ध्येत् इति कृत्वा तदनुकर्षणार्थं चकारः प्रयुक्तः सूत्रकृतः तच्च युक्तमेव किन्तु ऋत्यकः इति उत्तरसूत्रे पदान्ताः आकाः ऋतिपरे प्रकृत्या स्युः ह्रस्वश्च वा इति सूत्रार्थः इष्यते स न सिद्ध्येत् चानुकृष्टं नोत्तरत्र इति न्यायवशात् अस्मिन् सूत्रे चानुकृष्टं प्रकृत्यापदम् उत्तरत्र न अनुवर्तेत तस्मात् तत्र ह्रस्वे कृते तस्य विकारान्तं न भविष्यति विकारान्तरं न भविष्यति यदि विकारान्तरं स्यात् तर्हि ह्रस्वविधिरेव व्यर्थः स्यात् इत्येवं ह्रस्वविधानसामर्थ्यमाश्रित्य प्रकृतिभावः साधनीयः तर्हि तत्सामर्थ्याश्रयणं प्रकृतसूत्रेपि कर्तुं शक्यते तथा च तदर्थं कृतः चकारो व्यर्थः इति शेखरे एवमस्ति एतेन ह्रस्वाभावे प्रकृतिभावार्थं चकारः इति न्यासाद्युक्तम् अपास्तम् इत्युक्ते ह्रस्वग्रहणं व्यर्थमिति भाष्यकृतैव उक्तं किञ्च चकारस्य यत् प्रयोजनं न्यासकारेण कथितं तत्तु अन्यथा साधयितुं शक्यते तथा हि चक्री अत्र इत्यादौ इकोसवर्णे इति सूत्रेण चक्रि अत्र इति रूपम् इकोयणिजि इति सूत्रेण चक्रेत्र इति रूपं संहितायाः अविवक्षायां चक्री अत्र इति रूपं च सिद्ध्यति तथा च ह्रस्वयण्निरहितरूपसिद्ध्यर्थं चकारः अनावश्यकः एव अतः न्यासोक्तं न युक्तम् इति परशुशब्दात्
परश्वाः णस् वक्तव्यः इति वार्तिकेन नसि परशु नस् इति स्थिते आदिवृद्धौ पार्शु नस् इति जाते यचिभम् इति पदसंज्ञा नास्ति सिति च इति सूत्रेण पदसंज्ञया बाधात् पदत्वात् ओर्गुणः इत्यस्य अभावे यणादेशे पार्श्वम् इति रूपमिष्यते परन्तु इकोसवर्णे शाकल्यस्य ह्रस्वश्च इत्यनेन प्रकृतिभावः भावोऽपि अत्र विकल्पेन आपद्यते तत्र वार्तिककारः प्रतिषेधति न समासे सिति च इति समासे इकोसवर्णे इति सूत्रं न प्रवर्तते सितिपरे च न प्रवर्तते इति तदाशयः इदानीं ऋत्यकः इति सूत्रं शेखरे सवर्णार्थम् अनिगर्थञ्च इदम् इत्युक्तं तदाशयः इकोसवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रेण ह्रस्वसमुचितप्रकृतिभावः विकल्पेन विधीयते अनेनापि सूत्रेण स एव विधीयते किन्तु होतृ ऋकार इत्यादौ असवर्णे इति निषेधात् ब्रह्मा ऋषिः इत्यादौ ईकः अभावाच्च इकोसवर्णे इति न प्रवर्तते तादृशस्थले अनेन सूत्रेण ह्रस्वसमुचितप्रकृतिभावः अत्र कौमुद्यां पदान्ता इत्येव आर्च्छत् इति वाक्यं ऋत्यकः इति सूत्रस्य पदान्ताः अकः ऋतिपरे प्रकृत्या स्युः ह्रस्वश्च वा इत्यर्थः तत्र पदान्ताः इति येङः पदान्तादति इत्यतः प्रथमान्ततया अनुवृत्तं तथा च आकः पदान्तत्व अभावे सूत्रमिदं न प्रवर्तते आऋच्छत् आर्च्छत् इत्यत्र आकारः आडागमः धातोरवयवः न तु तस्य पदान्तत्वमस्ति सूत्रार्थे पदान्ता इत्यस्य अभावे अत्रापि प्रकृतिभावः प्रवर्तेत अत्र शेखरे एतेन आडश्च इति पुनर्वृद्धिविधानार्थेन चेन उस्योमांशु पररूपबाधवत् प्रकृतिभावस्यापि बाधेन इष्टसिद्धिः इत्यपास्तम् इति वाक्यमस्ति ओमांश्च इति सूत्रे भाष्ये उस्योमांशु आटः प्रतिषेधः इति वार्तिकमस्ति आटः ओमि आङि उसि च परे ओमांश्च उस्य पदान्तादिति सूत्राभ्यां प्राप्तस्य पररूपस्य प्रतिषेधो वक्तव्यः आडश्च इति वृद्धिरेव तु इष्यते इति वार्तिकार्थः आडश्च इति सूत्रे चकारग्रहणस्य पररूपबाधफलम् इत्युक्त्वा वार्तिकं प्रत्याख्यातं भाष्यकृत आडः अचिपरे वृद्धिः स्यात् इति वृद्धिं विधाय च इत्यनेन पुनरपि तस्या एव वृद्धेः पुनर्विधानेन यथा उसि ओमि आङि च परे प्राप्तं पररूपं बाध्यते तथा आऋच्छत् इत्यत्र ऋत्यक इत्यनेन प्राप्तः ह्रस्वसमुचितप्रकृतिभावोऽपि बाध्यतां ततश्च पदान्तग्रहणानुवृत्तिः व्यर्था इति कैश्चिदुक्तं किन्तु यद्यपि आऋच्छदित्यत्र तथा वक्तुं शक्यते तथापि बहुच् ऋग्वेदी बहुऋग्वेदी इत्यादौ बहुचः प्रत्ययत्वात् तत्रत्यस्य उकारस्य पदान्तत्व अभावात् प्राप्तस्य प्रकृतिभावस्य वारणं न सिद्ध्येत् तस्मात् पदान्तग्रहणानुवृत्तिः आवश्यकी एव इति सिद्धान्तः इदानीं वाक्यस्य टेः प्लुत उदात्तः इति सूत्रं सूत्रे वाक्यस्य इति किमर्थं तदभावे पदस्य इत्यधिकारसूत्रमिह सम्बध्येत तदा पदस्य टेः प्लुतः स्यादिति सूत्रार्थे सति वाक्यमध्ये विद्यमानानां पदानामपि टेः प्लुतः आपद्येत इति दोषः वाक्यस्य इति पदसत्त्वे तु वाक्यस्य अन्ते विद्यमानस्य पदस्य टेः प्लुतः सिद्ध्यति अनन्त्यस्य पदस्य टेः प्लुतो न भविष्यति सूत्रे टेरिति किमर्थं तदभावे अचश्च इति परिभाषा अनुरोधेन अचः इति षष्ठ्यन्तपदोपस्थानात् अजन्तस्यैव वाक्यस्य प्लुतः सिद्ध्येत् टिग्रहणे कृते तु वाक्यस्य टेः अचः प्लुतः इत्यर्थः वक्तुं शक्यते तथा च हलन्तवाक्यस्यापि प्लुतः सिद्ध्यति इदानीं प्रत्यभिवादे अशूद्रे इति सूत्रम् अत्र शेखरे प्रणामादिभिः आशिषं वाच्यमानः गुरुवादिः यत् प्रतिसम्भाषते तत् प्रत्यभिवादः न तु आशीर्वचनं शूद्रे आशीर्वादरूपप्रत्यभिवाद अभावेन अशूद्रे इत्यस्य वैयर्थ्यापत्तेः अत एव भाष्ये अशूद्रे इति किं कुशल्यसि तुषजका इत्युक्तम् इति तदाशयः अभिवादने कृते सति गुरुवादिभिः प्रयुज्यमानम् आशीर्वादवाक्यं प्रत्यभिवादः इति हरदत्तादिभिरुक्तं तदयुक्तं कुतः तथा सति अशूद्रे इति प्रतिषेधो व्यर्थः अभिवादे कृते सति
ब्राह्मणादिविषये यत् नियतानुपूर्वीकम् आशीर्वादवाक्यं गुर्वादिभिः प्रयोक्तव्यत्वेन स्मृतिषु विहितं तदेव प्रत्यभिवादश्चेत् तादृशः प्रत्यभिवादः शूद्रविषये नैव स्मृतिषु विहितः इति कृत्वा प्रत्यभिवादवाक्यान्ते विहितस्य प्लुतस्य शूद्रविषये प्राप्तेरेव अभावात् तस्मात् येन केनापि अभिवादे कृते सति गुर्वादिभिः प्रयुज्यमानं स्मृतिविहितं नियतानुपूर्वीकम् आशीर्वचनं वा अन्यद्वा सर्वमपि अनुग्रहप्रयुक्तं प्रतिवचनमिह प्रत्यभिवादशब्देन ग्राह्यं तथा च कुशल्यसि तुषजक इत्यादौ शूद्रविषयके प्रत्यभिवादवाक्ये प्राप्तस्य प्लुतस्य प्रतिषेधार्थम् अशूद्रे इति सार्थकं भवति।